श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। पूर्वस्मिन् पाठे अस्माभिः प्रतीयमानार्थस्य वाच्यादन्यत्वम् इत्यस्मिन् विषये किञ्चित् दृष्टम्। तत्रैव प्रतीयमानं पुनरन्यदेव वस्त्वस्ति वाणीषु महाकवीनाम् इत्यादि चतुर्थकारिका या वर्तते ध्वन्यालोकस्य प्रथमोद्योते, तस्याः कारिकायाः अर्थः किञ्चित् दृष्टः। इदानीं कारिकायाः आशयः कः इत्यपि पूर्वस्मिन् पाठे अस्माभिः दृष्टमस्ति। तथापि इदानीम् एकवारं तत् स्मरामः, स्मृत्वा अग्रे गच्छामः। प्रतीयमानं पुनरन्यदेव वाच्यात् वस्तु अस्ति, वाच्यात् अन्यदेव वस्तु अस्ति प्रतीयमानं। महाकवीनां वाणीषु अस्ति तत् प्रतीयमानं कुत्र अस्ति? महाकवीनां वाणीषु। यत्तत् सहृदयसुप्रसिद्धं प्रसिद्धेभ्यः अलङ्कृतेभ्यः प्रतीतेभ्यः वा अवयवेभ्यः व्यतिरिक्तत्वेन प्रकाशते। कथम्? अङ्गनासु लावण्यमिव। यथा हि अङ्गनासु लावण्यं पृथक् निर्वर्ण्यमानं पृथक् निर्वर्ण्यमानं निखिलावयवव्यतिरेकी। अवयवाः ये सन्ति, नासिका, नेत्रे, कपोलौ इत्यादि, तेषाम् अवयवानां सौन्दर्यं तु अस्त्येव, परन्तु समग्रसौन्दर्यं यद्भवति निखिलावयवव्यतिरेकी भवति। एकस्मिन् अवयवे निष्ठं न भवति। सर्वावयव पृथक्, सर्वावयवेभ्यः अपि पृथक् भवति। किम् अन्यदेव नाम सहृदयलोचनामृतं तत्त्वान्तरं। तत् अन्यत् नाम सामान्यं नास्ति, लोकसामान्यं नास्ति। सदृश तत्र सः अर्थः वाच्यसामर्थ्याक्षिप्तं वस्तुमात्रम् अलङ्कारः रसादयः इति अनेकप्रभेदप्रभिन्नः अग्रे दर्शयिष्यते इति वस्तुतः अस्याः कारिकायाः तात्पर्यं भवति। पश्यामः इदानीम् अग्रे। सहृदयसुप्रसिद्धम् इति अस्ति तत्र वृत्तौ। कः अर्थः? सहृदयजनेषु सुप्रसिद्धं। प्रसिद्धशब्दस्य सर्वप्रतीतत्वम् अलङ्कृतत्वं च अर्थः। सर्वेषामपि प्रतीतिर्भवति चेदेव खलु प्रसिद्धं भवति। व्यतिरिक्तत्वेन इत्युक्ते पृथक्त्वेन, निखिलावयवव्यतिरेकी, निखिलेभ्यः अवयवेभ्यः व्यतिरिक्तत्वेन नाम पृथक्त्वेन प्रतीयमानं। सहृदयलोचनामृतं, सहृदयानां लोचनयोः अमृतमिव। अमृतं यथा सुखं सन्तोषं ददाति तथा। तत्त्वान्तरम्, अन्यदेव तत्त्वं, तत्त्वान्तरं किमपि विशिष्टं तत्त्वं। लावण्यम्, अवयवसंस्थान अभिव्यङ्ग्यम् अवयवव्यतिरिक्तं धर्मान्तरं, तदेव लावण्यम्। अवयवानां निर्दोषता भूषणयोगः वा लावण्यं न। लावण्यं तु अन्यदेव, अन्यः एव धर्मः, कश्चन धर्मान्तरं तत्, अवयवेभ्यः अतिरिक्तः धर्मः। पुनः वाच्यसामर्थ्याक्षिप्तम्, इदं ध्वनेः भेदत्रयव्यापकं सामान्यलक्षणं वाच्यसामर्थ्याक्षिप्तम्। यद्यपि ध्वननं शब्दस्यैव व्यापारः वर्तते, तथापि अर्थसामर्थ्यस्य सहकारिणः सर्वत्र अनपायात्, नाम सर्वत्र अव्यभिचारी इत्यर्थः, सर्वत्र तद्भवत्येव इत्यर्थः। अनपायः नाम कदापि तस्य वियोगः न भवति। अर्थसामर्थ्यस्य सहकारः सर्वत्र अस्त्येव शब्दस्य, अत एव वाच्यसामर्थ्याक्षिप्तम् इत्युक्तम्। शब्दशक्तिमूल अनुरणनव्यङ्ग्येऽपि अर्थसामर्थ्यादेव प्रतीयमानस्य अवगतिर्भवति।
शब्दशक्तिः केवलम् अवान्तरसहकारिणी। तेन वाच्यसामर्थ्याक्षिप्तं वस्तुमात्रं, वाच्यसामर्थ्याक्षिप्तम् अलङ्कारः, वाच्यसामर्थ्याक्षिप्तः रसः, एवम् अन्वयः तत्र भवेत्। वाच्यसामर्थ्याक्षिप्तम् इत्येतत् भेदत्रयेषु अपि अन्वेति। अस्य प्रघट्टकस्य अभ्युत्थानं यत् प्रतीयमानार्थं सम्यक्तया साधयितुं ग्रन्थकारेण एतत् कृतमस्ति। नाम एतस्य विषयस्य किम् अभ्युत्थानं, किमर्थम् उत्थापितवान् एनं विषयं एषः ग्रन्थकारः इत्युक्ते प्रतीयमानार्थं सम्यक्तया साधयितुम्। उदाहरणपूर्वकं दर्शयिष्यते चेदेव स्पष्टता भवति। नो चेत् एषः किमपि वदति इति कदाचित् उपेक्षां कुर्युः। अतः अवश्यमेव वाच्यात् अन्य एव भवति प्रतीयमानार्थः इति साधयितुं, सोदाहरणं साधयितुम् अस्य प्रघट्टकस्य नाम अस्य सन्दर्भस्य उत्थापनं तेन कृतम्। यद्यपि प्रतीयमानस्य अर्थस्य प्रतीतिरेव तस्य सद्भावे प्रमाणमस्ति, तथापि द्विर्बद्धं सुबद्धं भवति इति न्यायेन आनन्दवर्धनाचार्यः अङ्गनासु लावण्यस्य दृष्टान्तं ददात्यत्र। अङ्गनासु लावण्यम् अप्रतग्भूतमपि अङ्गेभ्यः भिन्नं चमत्कारशाली वस्तुवत् प्रतीयते। तथैव प्रतीयमानः अर्थः अपि महाकवीनां वाणीषु वाच्यात् पृथक्त्वेन प्रतीयते। लावण्यं हि शब्दात् अवेदनीयं सहृदयैः अनुभूयमानं वस्तु। अत एव ग्रन्थकारः मूले यत्तत् इति सर्वनामद्वयं प्रयुङ्क्ते। यत्तत् प्रसिद्धावयवातिरिक्तमिति अस्ति खलु, यत् तत् इति। वृत्तौ च किमपि इति शब्देन अस्य व्याख्यानं करोति। यत्तत् शब्देन यः अर्थः भवति ज्ञायते तदेव किमपि इति, अनिर्वचनीयमित्यर्थः। विभाति लावण्यमिवाङ्गनासु अस्य दृष्टान्तस्य कारणद्वयं प्रतीयते। प्रथमं रसध्वनेः अभिप्रायेण वर्तते। यथा अङ्गनायाः लावण्यं शरीरावयवेषु विद्यमानमपि तेभ्यः अवयवेभ्यः पृथक्तया दृश्यते, यस्य शब्देन बोधः कारयितुं कर्तुं वा न शक्यते। तद्वत् एव सः अर्थः नाम प्रतीयमानार्थः। द्वितीयं वाच्यव्यङ्ग्ययोः अभिप्रायेण वर्तते। यथा अङ्गनायाः लावण्यम् अङ्गं च पृथक्तया वर्तते, तथापि तयोः यथा अभेदबुद्धिः जनेषु भवति, तथैव वाच्यप्रतीयमानयोः भिन्नयोः अपि अभेदबुद्धिः भवति। किन्तु प्रतीयमानः अर्थः वाच्यादतिरिक्तः अनुभवैकगोचरः चमत्कारसारश्च अर्थः वर्तते। लावण्यस्य लक्षणं केनापि एवम् उक्तमस्ति। मुक्ताफलेषु छायायाः तरलत्वमिवान्तरा प्रतिभाति यदङ्गेषु तल्लावण्यमिहोच्यते इति। एवं भूतस्य प्रतीयमानस्य तावत् द्वौ भेदौ स्तः। लौकिकः इति प्रथमः। अयं लौकिकः भेदः स्वशब्दवाच्यतां कदाचित् अधिशेते। स च विधिनिषेधादि अनेकप्रकारः वस्तुशब्देन उच्यते। सः अपि द्विविधः। यः पूर्वं क्वापि वाक्यार्थे अलङ्कारभावम् उपमादिरूपतया अन्वभूत्, इदानीं तु अनलङ्काररूप एव अन्यत्र गुणीभावाभावात्। तद्रूपता भावेन उपलक्षितं वस्तुमात्रम् उच्यते। मात्रशब्देन रूपान्तरम् अत्र निराकृतम्। अलङ्कारध्वनिः इति व्यवहारस्तु ब्राह्मणश्रमणन्यायेन। यथा पूर्वं ब्राह्मणः, इदानीं श्रमणः। श्रमणः नाम सन्यासी इत्यर्थः। इदानीं श्रमणः सञ्जातः, यद्यपि पूर्वं ब्राह्मणः एव आसीत्।
तदा तस्य कृते ब्राह्मणश्रमण इति व्यवहारः भवति। पूर्वप्रत्यभिज्ञाबलेन तथा भवति। पूर्वं ब्राह्मणः आसीत् खलु, अतः केवलं श्रमणः इति न उच्यते, ब्राह्मणश्रमणः इति उच्यते। कथं? पूर्वप्रत्यभिज्ञाबलेन। तथैव पूर्वं वाच्यतया उपमादि अलङ्कार एव इदानीं चमत्कारातिशयतया प्रधानः जातः। अतः सः कीदृशः भवति? उपमाद्यलङ्कारः अलङ्कार्यः भवति, अलङ्कारः न। एषः विषयः स्पष्टं ज्ञातव्यः। इदानीम् अलङ्कारग्रन्थेषु अलङ्काराणां निरूपणं भवति खलु, तत्र सर्वत्रापि वाच्य अलङ्काराणां निरूपणं भवति, उपमा, रूपकम् इत्यादि। परन्तु ते एव अलङ्काराः यदि ध्वन्यन्ते, प्रतीयमानरूपेण यदा ध्वन्यन्ते, तदा ते अलङ्कार्याः भवन्ति, न तु अलङ्काराः। किन्तु ब्राह्मणश्रमणन्यायेन इदमुच्यते। वस्तुतः अलङ्कार्यः न भवति, अलङ्कार एव भवति। अत एव अस्माभिः व्यवहारः कथम् उच्यते, व्यवहारः कथं क्रियते? अलङ्कारध्वनिः इति क्रियते, अलङ्कार्यध्वनिः इति न क्रियते। वस्तुतः सः तत्र अलङ्कार्यः, अलङ्कार्यध्वनिः इत्येव वक्तव्यम् अस्माभिः। तथापि ब्राह्मणश्रमणन्यायेन किम् उच्यते? पूर्वं ते अलङ्कारत्वेनैव दृष्टाः अस्माभिः इति हेतोः अलङ्कारध्वनिः इति उच्यते। द्वितीयः भेदः अस्ति काव्यव्यापारैकगोचरः भवति इति। अयं स्वप्नेपि न स्वशब्दवाच्यः भवति, लौकिकव्यवहारपतितः अपि न भवति, किन्तु शब्दसमर्प्यमाणः सहृदयहृदयसंवादभाक् विभावानुभावसमुचितः प्राङ्निविष्टरत्यादिवासनारूपः स्वसंविदानन्दः चर्वणा व्यापारैकगम्यः रसध्वनिः अस्ति। स च ध्वनिरेव इति। स एव मुख्यतया काव्यस्य आत्मा। अलङ्कारध्वनौ वस्तुध्वनौ तु आत्मत्वव्यवहारस्तु औपचारिकः भवति। स्पष्टं ज्ञातव्यम् अयं विषयः। ध्वनेः भेदत्रयं सूचितं खलु, वस्तुध्वनिः, अलङ्कारध्वनिः, रसध्वनिः इति। तत्र काव्यस्य आत्मा कः ध्वनिः इत्युक्ते रसध्वनिरेव प्राधान्येन काव्यस्य आत्मा। अलङ्कारध्वनिः अपि काव्यस्य आत्मा, वस्तुध्वनिः अपि काव्यस्य आत्मा इति व्यवहारः किमर्थं क्रियते? औपचारिकरूपेण क्रियते। तत्रापि ध्वनिः अस्ति खलु, अतः। यतोहि काव्यस्य आत्मा ध्वनिः इति उक्तम् आनन्दवर्धनेन। तेन अलङ्कारध्वनावपि ध्वनिरस्ति, वस्तुध्वनावपि ध्वनिरस्ति। अत एव तत्रापि आत्मत्वम् औपचारिकतया अङ्गीक्रियते। किन्तु वस्तुतः काव्यस्य आत्मा भवति रसध्वनिरेव। एवं सः प्रतीयमानः वाच्यसामर्थ्याक्षिप्तं वस्त्वलङ्कारभेदेन, वस्त्वलङ्काररसभेदेन त्रिधा भवति इति अग्रे वयं पश्यामः। तेषु सर्वेषु भेदेषु वाच्याद् भेदः वर्तते। त्रिविधेषु ध्वनिभेदेषु वस्तुध्वनिरूपः प्रथमः एव भेदः वाच्यात् अतिदूरे भवति। अन्ययोः नाम अलङ्काररसरूपयोः ध्वन्योः वक्तव्यं किमस्ति? वाच्यादन्यं भवतः इति वक्तव्यं किमस्ति? स्वयं ज्ञायते तत्। वस्तुध्वनिरेव भिन्नं भवति वाच्याद् इत्युक्ते अलङ्कारध्वनिः वस्तुध्वनिस्तु भवत्येव। एवं प्रतीयमानस्य वस्तुनः वाच्यवस्तुनः भेदं प्रदर्शयितुं क्रमेण 5 उदाहरणानि प्रदाय विवृणोति आनन्दवर्धनाचार्यः। तेषां विषयं वयम् अग्रिमपाठे पश्यामः।